श्रीमद् वाल्मीकि रामायणं द्वितीयः सर्गः अयोध्याकाण्डं द्वितीयः सर्गः जगजीर्णोऽहं भरक्षमे रामे राज्यभारं निवेश्य विश्राममाकाङ्क्षामि इति दशरथः स्वोद्देशं परिषत्स्थान् शशंस ते तदनुमेनिरेथ तदभिप्राय जिज्ञासु दशरथो राम यौवराज्यकाङ्गोकरणकारणं पप्रच्च तेप्य संख्येयम् असंख्येयम् रामगुणान् संवर्ण्याङ्गीकृतं राम यौवराज्यं समर्थयां बभूव तत्सम्पादने च त्वरयामासुः ततः परिषदं सर्वा मामन्त्र्य वसुधातिपः हितमुदर्शनं चैवं मुवाच प्रतितं वचः धुन्दुभिस्वरकल्पेन गम्भीरेणानुनादिना स्वरेण महता राजा जीमूत इव नादयन् राजलक्षणयुक्तेन कान्तेनानुपमेन च उवाच रसयुक्तेन स्वरेण नृपतिर्नृपान् विदितं भवतामेतत् यथा मे राज्यमुत्तमं पूर्वकैर्मम राजेन्द्रै सुतवत्परिपालितं सोऽहमिक्ष्वाकुभिः सर्वैः नरेन्द्रैः प्रतिपालितं श्रेयसा योक्तुमिच्छामि सुकार्हमखिलं जगत् मयाप्याचरितं पूर्वैः पन्थानमनुगच्छत प्रजा नित्यमनिन्द्रेण यशाशक्तयभिरक्षिता इदं शरीरं कृत्स्नस्य लोकस्य चरताहितं पाण्डुरस्यातपत्रस्य छायायां जरितं मया प्राप्य वर्षसहस्राणि बहून्यां यूंषि जीवतः जीर्णयस्यास्य शरीरस्य विश्रान्तिम अभिरोचते राजप्रभावजुष्टां च दुर्वहामजितेन्द्रियः परिश्रान्तोऽस्मि लोकस्य गुर्वीं धर्मधुरम्बहन् सोऽहं विश्राममिच्छामि पुत्रं कृत्वा प्रजाहिते सन्निकृष्टानि मां सर्वान् अनुमान्य द्विजर्षभान् अनुजातो हि मां सर्वैर्गुणैः श्रेष्ठो ममात्मजः पुरन्दरसमो वीर्ये रामः परपुरञ्जयः पुरन्दरसमो वीर्ये रामः परपुरञ्जयः तं चन्द्रमिव पुष्येण युक्तं धर्मभृतां वरं यौवराज्ये नियोक्तास्मि प्रातः पुरुषपुङ्गवम् अनुरूपः सवो नाथो लक्ष्मीवान् लक्ष्मणाग्रजः त्रैलोक्यमपि नाथेन येन स्यान्नाथवत्तरम् अनेन श्रेयसा सद्यः संयोक्ष्येऽहमिमां महीं गतक्लेशो भविष्यामि सुते तस्मिन् निवेश्य वै यदि तं मेऽनुरूपार्थं मया साधु सुमन्त्रितं भवन्तो मेऽनुमन्यन्तां कथं वा करवाण्यहम् यद्यप्येषा मम प्रीतिर्हितमन्यद्विचिन्त्यताम् अन्या मध्यस्थचिन्ता तु विमर्धाभ्या विमर्धाभ्याधेकोधयाम् इति ब्रुवन्तं मुदिताः प्रत्यनन्दन् नृपा नृपं वृष्टिमन्तं महामेघं नर्दन्त इव बर्हिणः स्निग्धो नुनादः सञ्जज्ञे ततो हर्ष समीरितः जनौ
दुष्टसन्नादौ मेदिनीं कम्पयन्निव तस्य धर्मार्थविदुषो भावमाज्ञाय सर्वशः ब्राह्मणा फलमुख्याश्च पौरजानपदैः सह समेत्यते मन्त्रयितुं समतागतबुद्धयः ऊचुष्य मनसा ज्ञात्वा वृद्धं दशरथं नृपम् अनेकवर्षसाहस्रो वृद्धसत्त्वमसि पार्थिव सरामं युवराजानम् अभिषिच्छन् अभिषिञ्चस्व पार्थिवम् इच्छामोहि महाबाहुं रघुवीरं महाबलं राजेन गजेन महता यान्तं रामं छत्रावृताननं गजेन महता यान्तं रामं छत्रावृताननम् इति तद्वचनं श्रुत्वा राजा तेषां मनःप्रियम् अजानन्निव जिज्ञासुरिदं वचनमब्रवीत् श्रुत्वै तद्वचनं यन्मे राघवं पतिमिच्छत राजानः संशयोऽयं मे तदिदं ब्रूत तत्त्वतः कथं नु मयि धर्मेण पृथिवीमनुषा सति भवन्तो द्रष्टुमिच्छन्ति युवराजं महाबलं ते तमूचुर्महात्मानः पौरजानपदैः सह बहवो नृपकल्याणगुणाः सन्ति सुतस्य ते गुणान् गुणवतो देव देवकल्पस्य धीमतः प्रियानानन्दनान् कृत्स्नान् प्रवक्ष्यामोऽद्य तान् शृणु दिव्यैर्गुणैः शक्रसमो रामः सत्यपराक्रमः इक्ष्वाकुभ्योऽपि सर्वेभ्यो ह्यतिरिक्तो विशाम्पते रामः सत्पुरुषो लोके सत्यः सत्यपरायणः साक्षाद् रामाद्विनिवृद्धो धर्मश्चापि श्रिया सः प्रजा सुखत्वे चन्द्रस्य वसुधाया क्षमागुणैः बुद्धया बृहस्पतेस्तुल्यो वीर्ये साक्षाच्छचीपतेः धर्मज्ञ सत्यसङ्घ सन्धश्च शीलवाननसूयकः शान्तः सान्त्वयिता श्लक्ष्ण कृतज्ञो विजितेन्द्रियः मृदुश्च स्थिरचित्तश्च सदा भव्यो नसूयकः प्रियवादी च भूतानां सत्यवादी च राघवः बहुश्रुतानां वृद्धानां ब्राह्मणानाम् उपासिता तेनास्येहातुला कीर्तिर्यशस्तेजश्च वर्धते देवासुरमनुष्याणां सर्वास्त्रेषु दिशा विशारदः सम्यग् विद्याव्रतस्नातो यथावत् साङ्गवेदवित् गान्धर्वे च भुवि श्रेष्ठो बभूव भरताग्रजः कल्याणाभिजनः साधुरदीनात्मा गहामतिः विजैरभिनीतश्च श्रेष्ठैर्धर्मार्थ नैपुणैः यदा व्रजित् सङ्ग्रामं ग्रामार्थे नगरस्य वा गत्वा सौमित्रिसहितो नाविजित्य निवर्तते सङ्ग्रामात् पुनरागत्य कुञ्जरेण रथेन वा पौरान् स्वजनवन्नित्यं कुशलं परिपृच्छति पुत्रेष्वग्रिषु दारेषु प्रेष्य शिष्यगुणेषु च निखिलेनानुपूव्या च पिता पुत्राणि वौरसान् शुश्रूषन्ते च वः शिष्या कच्चिद् वर्मसुदंशिताः इति वः पुरुषव्याघ्रः सदा रामोऽभिभाषते व्यसनेषु मनुष्याणां भृशं भवति दुःखितः
उत्सवेषु च सर्वेषु पितेव परितुष्यति सत्यवादी महेश्वासो वृद्धसेवी जितेन्द्रियः स्मितपूर्वाभिभाषी च धर्मं सर्वात्मनाश्रितः सम्यग्योक्ता श्रेयसाञ्चनन् विगृह्य कथारुचिः उत्तरोत्तरयुक्तौ च वक्ता वाचस्पतिर्यथा सुभ्रूरायथ तां राक्षः साक्षाद् विष्णुरिव स्वयं रामो लोकाभिरामोऽयं शौर्यवीर्यपराक्रमैः प्रजापालनसंयुक्तो न राघोपहतेन्द्रियः शक्तस्त्रैलोक्यमप्येष भोक्तुं किं नु महीमिमां नास्य क्रोधप्रसादश्च निरर्थोऽस्ति कदाचन हन्त्येष नियमाद्वध्यान्वध्येषु न कुप्यति युनकत्यर्थैः प्रहृष्यश्च तमसौ यत्र तुष्यति दान्तैः सर्वप्रजाकान्तैः प्रीतिसञ्जननैर्नृणां गुणैर्वीरोच्यते रामो दीतः सूर्य इवांशुभिः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं लोकपालोपमं नाथं मखामयतमेदिनी वत्स श्रेयसी जातस्ते दिष्ट्यासौ तव राघवः दिष्ट्या पुन्नगुणैर्युक्तो दिष्ट्या पुत्रगुणैर्युक्तो मारीचैव कश्यपः बलमारोग्यमायुश्च रामस्य विदितात्मनः देवासुरमनुष्येषु सगन्धर्वोरग्येषु च आशंसते जनः सर्वो राष्ट्रे पुरवरे तथा आभ्यन्तरश्च बाह्यश्च पौरजानपदो जनः स्त्रियो वृद्धास्तरुण्यश्च सायं प्रातः समाहिताः सर्वा देवा नमस्यन्ति रामस्फार्ते मनस्विनः तेषां तद्याचितं देव त्वत्प्रसादात् समृद्ध्यताम् राममिन्दीवरश्यामं सर्वशत्रुनिबर्हणं पश्यामो यौवराज्यस्थं तव राजोत्तमात्मजं तं देवदेवोपममात्मजं ते सर्वस्य लोकस्य हिते निविष्टं हिताय न क्षिप्रमुदारजुष्टं मुदाभिषेक्तुं वरदस्त त्वमर्हसि इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे द्वितीयः सर्गः।